इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता आदौ मुख्यवार्ताः पंजाबस्य नूतन मुख्यमन्त्रिणः घोषणा अद्य संजाता चरणजीत सिंह चन्नी नूतनः मुख्यमन्त्री भविष्यति उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः उक्तवान् यत् राज्ये भाजपादलस्य सार्ध चतुः वर्षात्मकः सुशासनकालः सम्पन्नः एषा एका बृहत्तमा उपलब्धिः देशे साम्प्रतं यावत् त्रिचत्वारिंशल्लक्षाधिक अशीति कोटि लाभार्थिनः सूच्यौषधं प्राप्तवन्तः स्वस्थतामितिः समेध्य 97.68 परिमिता अस्ति प्रधानमन्त्री नरेन्द्रमोदी विभिन्नेषु अवसरेषु प्राप्तानां स्वीय उपहाराणां प्रतिक्रोशकार्ये सहभागाय जनान् निवेदितवान् देशस्य विभिन्नेषु भागेषु गणेश प्रतिमानां विसर्जनेन समं 10-दिनात्मकः गणेश उत्सवः अद्य सम्पन्नः अपि च ऐषमः आईपीएल क्रिकेट क्रीडा स्पर्धा अद्य प्रभृति समारभते प्रियाः श्रोतारः कोविड देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम् भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु अनवधानतां नैव आचरन्तु सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु मुखनासिकावरकं धारयन्तु सामाजिक दूरतां पालयन्तु पाणिपादं च यथासमयं प्रक्षालयन्तु औषधम् अपि सावधानता अपि इदानीं वार्ताः विस्तरेण पंजाबस्य नूतनः मुख्यमन्त्री चरणजीत सिंहः चन्नी भविष्यति एतद्विषयिणी घोषणा अद्यैव जाता अयं कदा पदगोपनीयतायाः शपथं ग्रहीष्यति इति सूचना प्रतीक्षमाणा अस्ति अवधेयं यत् गतदिने पंजाबस्य मुख्यमन्त्री कैप्टन अमरिन्दर सिंहः स्वपदात् त्यागपत्रं प्रदत्तवान् आसीत् उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे मार्गदर्शने च उत्तरप्रदेशस्य सर्वांगीण विकासः भवति राज्यस्य परिदृश्यं परिवर्तितमस्ति सुरक्षायाः अथ सुशासनस्य विषये चिन्तयामः चेत् राज्ये अभूतपूर्वः विकासः सञ्जातः अस्ति येन राज्ये निवेश विकासश्च भृशं वर्धितः अस्ति मुख्यमन्त्री कथितवान् यत् विगतेभ्यः सार्धचतुर्वर्षेभ्यः राज्ये हिंसाचारः नैव दुरापादितः निवेशस्य अनुकूल वातावरणकारणेन वाणिज्यदृशा सुगमतायां राज्यम् इदानीं द्वितीये स्थाने विराजते इतः प्राक् राज्यं चतुर्दशे स्थाने आसीत् अवधेयं यत् मुख्यमन्त्रिणा योगी आदित्यनाथेन निजकार्यकालस्य सार्धचतुर्वर्षपूर्तिम् अभिलक्ष्य अद्य वार्ताहरैः समं सम्भाषते स्म तेन कथितं यत् अस्मिन् अवधौ राज्येन नैकाः महत्वपूर्णाः उपलब्धीः अधिगताः अर्थव्यवस्थादृष्ट्या देशस्य द्वितीयं स्थानं प्राप्तवत् अस्ति राज्यस्य कोटितोऽधिकेभ्यः युवभ्यः वृत्त्यवसराः प्रदत्ताः अत्रान्तरे तदीय प्रशासनेन राज्ये प्रचाल्यमानाः कार्ययोजनाश्चापि तेन सविस्तरं वर्णिताः राष्ट्रव्यापिनः सूच्यौषध प्रयोगाभियाने देशे साम्प्रतं यावत् 43.8 लाख सूच्यौषधं प्राप्तवन्तः स्वस्थतामितिः समेध्य 97.68 परिमिता सञ्जाता केन्द्रीय स्वास्थ्य मन्त्रालयः सूचितवान् यत् विगते अहोरात्रे प्रायः 42.85 लाख लाभार्थिभ्यः सूच्यौषधं प्रदत्तम् समानमेव काले प्रायः 99.38 लाख महामारि पीडिताः जनाः आरोग्यं प्राप्तवन्तः देशे विगते अहोरात्रे भूयोपि 70.30 लाख जनाः महामारीतः संक्रमिताः प्राप्ताः स्वास्थ्यमन्त्रालयः सूचितवान् यत् अधिदेशं कोरोना परीक्षणस्य क्षमतायाः विस्तारः विधीयते
अद्यावधि 23,55,55,000,000 कोरोना परीक्षणानि सम्पन्नानि। संस्कृतवार्ताया संस्करणमिदं इदानीम् आकाशवाणीत प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्या अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair चलद्रभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी नागरिकान् अध्यर्थितवान् यत् तेन विभिन्नेष् अवसरेष् उपहारा स्मृतिचिह्नानि च लब्धानि, तेषां प्रतिक्रोशकार्यं विधीयते। भवन्तः तत्प्रतिक्रोशकार्ये सहभागं कुर्वन्तु। सः ट्वीट् सन्देशे लिखितवान् यत् उपहारैः सञ्चितः राशिः नमामि गंगे कार्यक्रमे व्ययीकरिष्यते। श्रीमोदी उक्तवान् यत् उपहारेष् भारतीय ओलम्पिक नायकैः प्रदत्तानि विशेष स्मृतिचिह्नानि अपि योजितानि सन्ति। नागर विमानन मन्त्रालयेन 85%-मितं आसन क्षमता संयुतं विमान संचालनम् अनुमतम्। मन्त्रालयेन एतत्सम्बद्धस्य अगस्त 12-दिनांकस्य आदेशे संशोधनं कृत्वा निर्णयः एषः प्रकाशितः अस्ति। अवधेयं यत् विमानन संचालनस्य अथ विमानयात्रायाः समेधमानायाः स्थितेः समीक्षायाः अनन्तरं अयं निर्णयः विहितः अस्ति। अत्रान्तरे कोविड सम्बद्धाः अन्ये समेऽपि प्रतिबन्धाः पूर्ववत् एव पालयिष्यन्ते। अद्य मुम्बईनगरे भगवतः गणेशस्य प्रतिमानां विसर्जनं निधाय सुरक्षायाः सुदृढ प्रबन्धाः प्रकल्पिताः सन्ति। कोरोना महामार्याः प्रकोपं ध्यात्वा मुम्बई नगरपालिका अनेकान् दिशानिर्देशान् प्रख्यापितवती अस्ति। अस्माकं वार्ताहरस्य अनुसारं सद्य एव संदिग्धानां आतंकवादिनां निगडनं ध्यात्वा आरक्षिबलं विशेषतया संचेतितम् अस्ति। मुम्बई आरक्ष्यनुसारं सुरक्षायै सम्बन्धित विभागानां व्यवस्था कृतास्ति। महत्वपूर्णेष् प्रतिष्ठानेष् संवेदनशीलेष् स्थानेष् चापि सुरक्षाया दृढप्रबन्धा प्रकल्पिता सन्ति। प्रवर्तमाने वर्षे राष्ट्रं स्वतन्त्रताया 75-वर्षपूर्तिम् आमानयति। अत्र उपलक्ष्ये प्रशासनेन आजादी का अमृत महोत्सवस्य अन्तर्गतम् अनेके कार्यक्रमा आयोज्यमाना सन्ति। अत्रैव श्रृंखलायाम् आकाशवाणी अपि प्रश्न प्रतियोगिताया विशिष्ट श्रृंखलापदम् कार्यक्रमं प्रतिसप्ताहं सोमवासरे मंगलवासरे च प्रात वार्ता प्रसारणे आयोजयति। प्रतियोगिताया विषय भारतस्य स्वतन्त्रता आन्दोलनम् अस्य गौरवप्रद इतिहास इति अस्ति। अपि च एष कार्यक्रम अग्रिमवर्षस्य अगस्त 15-दिनांकं यावत् प्रवर्तयिष्यते। विदेशमन्त्री डॉ एस जयशंकर अद्य भारत यात्रारतस्य सऊदी अरबदेशस्य स्वीयं समकक्षं मिलितवान्। अयं मेलन कार्यक्रम नवदिल्ल्या हैदराबाद भवने आयोजित आसीत्। ऐषम आईपीएल क्रिकेट क्रीडा स्पर्धा अद्य प्रभृति समारभते। दुबई अन्ताराष्ट्रिय क्रीडांगणे इयं स्पर्धा सायं 7:30 प्रारप्स्यते। स्पर्धायाः आरम्भे मुम्बई इण्डियंस दलं चेन्नई सुपर किंग्स वृन्दं सम्मुखीकरिष्यति। ध्येयं यत् प्रवर्तमान वर्षे एप्रिल मे मासयोः आयोजिता इयं आईपीएल स्पर्धा कोरोना कारणेन स्थगिता आसीत्। इति वार्ताः।